श्री संकटनाशन हनुमान स्तोत्रम्। सर्वारिष्ट निवारकं शुभकरं पिङ्गाक्षमक्षापहं। सीतान्वेषण तत्परं कपिवरं कोटीन्दुसूर्यप्रभं। लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं। देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। ख्यातः श्रीरामदूतः पवनतनुभवः पिङ्गलाक्षः शिखावन्। सीताशोकापहारी दशमुखविजयी लक्ष्मणप्राणदाता। आनेता भेषजार्द्रेर्लवणजलनिधेः लङ्घने दीक्षितो यः। वीरश्रीमान् हनुमान् मम मनसि वसन् कार्यसिद्धं तनोतु। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता। अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। सर्वारिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहं। सीतान्वेषण तत्परं कपिवरं कोटीन्दुसूर्यप्रभं। लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं। देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। ख्यातः श्रीरामदूतः पवनतनुभवः पिङ्गलाक्षः शिखावन्। सीताशोकापहारी दशमुखविजयी लक्ष्मणप्राणदाता। आनेता भेषजार्द्रेर्लवणजलनिधेः लङ्घने दीक्षितो यः। वीरश्रीमान् हनुमान् मम मनसि वसन् कार्यसिद्धं तनोतु। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता। अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। सर्वारिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहं। सीतान्वेषण तत्परं कपिवरं कोटीन्दुसूर्यप्रभं। लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं। देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। ख्यातः श्रीरामदूतः पवनतनुभवः पिङ्गलाक्षः शिखावन्। सीताशोकापहारी दशमुखविजयी लक्ष्मणप्राणदाता। आनेता भेषजार्द्रेर्लवणजलनिधेः लङ्घने दीक्षितो यः। वीरश्रीमान् हनुमान् मम मनसि वसन् कार्यसिद्धं तनोतु। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता। अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। सर्वारिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहं। सीतान्वेषण तत्परं कपिवरं कोटीन्दुसूर्यप्रभं। लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं। देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। ख्यातः श्रीरामदूतः पवनतनुभवः पिङ्गलाक्षः शिखावन्।
सीताशोकापहारी दशमुखविजयी लक्ष्मणप्राणदाता आनेता भेषजार्द्रेर्लवणजलनिधेः लङ्घने दीक्षितो यः वीरश्रीमान् हनुमान् मम मनसि वसन् कार्यसिद्धं तनोतु मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत् सर्वारिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहं सीतान्वेषणतत्परं कपिवरं कोटीन्दुसूर्यप्रभं लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे ख्यातः श्रीरामदूतः पवनतनुभवः पिङ्गलाक्षः शिखावन् सीताशोकापहारी दशमुखविजयी लक्ष्मणप्राणदाता आनेता भेषजार्द्रेर्लवणजलनिधेः लङ्घने दीक्षितो यः वीरश्रीमान् हनुमान् मम मनसि वसन् कार्यसिद्धं तनोतु मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत् सर्वारिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहं सीतान्वेषणतत्परं कपिवरं कोटीन्दुसूर्यप्रभं लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे ख्यातः श्रीरामदूतः पवनतनुभवः पिङ्गलाक्षः शिखावन् सीताशोकापहारी दशमुखविजयी लक्ष्मणप्राणदाता आनेता भेषजार्द्रेर्लवणजलनिधेः लङ्घने दीक्षितो यः वीरश्रीमान् हनुमान् मम मनसि वसन् कार्यसिद्धं तनोतु मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत् सर्वारिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहं सीतान्वेषणतत्परं कपिवरं कोटीन्दुसूर्यप्रभं लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे ख्यातः श्रीरामदूतः पवनतनुभवः पिङ्गलाक्षः शिखावन् सीताशोकापहारी दशमुखविजयी लक्ष्मणप्राणदाता आनेता भेषजार्द्रेर्लवणजलनिधेः लङ्घने दीक्षितो यः वीरश्रीमान् हनुमान् मम मनसि वसन् कार्यसिद्धं तनोतु मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये बुद्धिर्बलं यशोधैर्यं
निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। सर्वारिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहं सीतान्वेषणतत्परं कपिवरं कोटीन्दुसूर्यप्रभं लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। ख्यातः श्रीरामदूतः पवनतनुभवः पिङ्गलाक्षः शिखावन् सीताशोकापहारी दशमुखविजयी लक्ष्मणप्राणदाता आनेता भेषजार्द्रैर्लवणजलनिधेः लङ्घने दीक्षितो यः वीरश्रीमान् हनुमान् मम मनसि वसन् कार्यसिद्धं तनोतु। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। सर्वारिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहं सीतान्वेषणतत्परं कपिवरं कोटीन्दुसूर्यप्रभं लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। ख्यातः श्रीरामदूतः पवनतनुभवः पिङ्गलाक्षः शिखावन् सीताशोकापहारी दशमुखविजयी लक्ष्मणप्राणदाता आनेता भेषजार्द्रैर्लवणजलनिधेः लङ्घने दीक्षितो यः वीरश्रीमान् हनुमान् मम मनसि वसन् कार्यसिद्धं तनोतु। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। सर्वारिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहं सीतान्वेषणतत्परं कपिवरं कोटीन्दुसूर्यप्रभं लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। ख्यातः श्रीरामदूतः पवनतनुभवः पिङ्गलाक्षः शिखावन् सीताशोकापहारी दशमुखविजयी लक्ष्मणप्राणदाता आनेता भेषजार्द्रैर्लवणजलनिधेः लङ्घने दीक्षितो यः वीरश्रीमान् हनुमान् मम मनसि वसन् कार्यसिद्धं तनोतु। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। सर्वारिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहं सीतान्वेषणतत्परं कपिवरं कोटीन्दुसूर्यप्रभं लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेवविनुतं काकुत्स्थदूतं भजे। ख्यातः श्रीरामदूतः पवनतनुभवः
पिङ्गलाक्षः शिखावन् सीताशोकापहारी दशमुखविजयी लक्ष्मणप्राणदाता आनेता भेषजार्द्रेर्लवणजलनिधेः लङ्घने दीक्षितो यः वीरश्रीमान् हनुमान् मम मनसि वसन् कार्यसिद्धं तनोतु मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। श्रीसङ्कटनाशन हनुमान स्तोत्रम् श्रीहनुमतार्पणमस्तु। ॐ श्रीहनुमते नमः।